नगराणां कोलाहलात् दूरे पश्चिमघट्टानां क्रोडे प्रकृते सौन्दर्यस्य निःशब्दतायाः च मध्ये एकं प्रशान्तं ज्ञानप्रस्थानं वर्तते। स्वयमेव गुरोः सन्निधौ स्थित्वा ज्ञानं प्राप्तुं यत्र शक्यते तत्स्थानं तदेव आर्षविद्यागुरुकुलम् अनैकट्टी। आर्षविद्यागुरुकुलं पूज्य स्वामी दयानंद सरस्वतीभिः महाभागैः स्थापिता। आर्षविद्या इति प्राचीनकालात् ऋषिभ्यः अस्मभ्यं प्रदीयमाना ज्ञानपरम्परा सम्प्रदायः। वेदाः, वेदान्तः, संस्कृतं तेषां बोधनाय च आवश्यकानि बहूनि शास्त्राणि। एतानि सर्वाणि एकेन जीवनविधानेन एकया गुरुशिष्यपरम्परया अनुवर्तयितुं प्रयत्नं कुर्वत् अस्ति। इदम् आर्षविद्यागुरुकुलम्। शास्त्रं साम्प्रदायः साधना च यत्र मिलन्ति तत् पवित्रस्थानम् आर्षविद्यागुरुकुलम्। पूज्य स्वामिनः दृष्ट्या वेदान्ततत्त्वं केवलं पुस्तके विद्यमानं विषयज्ञानं नास्ति। तत् अस्मद्विषये, अस्माकं जीवनविषये, अस्माकं यथार्थस्वरूपं ज्ञातुम् उपायभूतं शास्त्रम्। तेषां महापुरुषाणाम् आशये स्थापितम् इदम् आर्षविद्यागुरुकुलम्। अद्य एतद् गुरुकुलं पारम्परिकगुरुशिष्यसाम्प्रदायः अग्रे सञ्चालयन्तः सन्ति पूज्यस्वामिनः सदात्मानन्द सरस्वती महाभागाः। गुरुकुलं गुरोः कुलं गुरुकुलं। विद्याप्राप्त्यर्था संस्था गुरुकुलमिति लक्षणया उच्यते। गुरुकुलमिति अस्य अर्थः विद्याप्राप्तिसंस्था। कस्याः विद्यायाः प्राप्तिः अत्र भवति इति चेत् आर्षविद्यायाः गुरुकुलम्। ऋषेः इयम् आर्षा, आर्षा च असो विद्या आर्षविद्या। या विद्या ऋषिभ्यः प्राप्ता सा विद्या आर्षविद्या इति उच्यते। आर्षविद्या यत्र लभ्यते सा संस्था आर्षविद्या गुरुकुलम् इति उच्यते। अतः पूज्य स्वामिना आर्षविद्या गुरुकुले वेदान्तविद्यया सह संस्कृतस्य व्याकरणस्य च अध्ययनं कार्यते। And I met Puja Swamiji, and I had a blessing to study here in this Arshavidya Gurukulam Anaikati with Swami Sadatmanandaji. I feel very blessed to have him, so that I can say that I have this Mahapurusha Samshayaha in my life. So because of him I could study in depth the Shankara Bhashyam and understand the Shankara Bhashyam and how to read, how to study, guidance in life. Ever grateful. I welcome you all to this place. We will start this orientation session with a small bhajan. I will sing and you can repeat after me. Mahaganapate namostute. Mahaganapate namostute. Mahaganapate namostute. Mahaganapate namostute. In 2019, I came here to join 2 years long-term Vedanta course here with Swami Sadatmananda Saraswati ji. It's a very good place here for learning Vedanta, Sanskrit and all the scriptural texts. Swamiji is a very good teacher and I enjoy coming here. गुरुकुलम् इति केवलं पठनस्थानं न भवति। पूज्य श्री स्वामी दयानंद सरस्वती महोदयैः
आरब्धे अस्मिन् गुरुकुले वेदान्तः केवलं पुस्तकेषु एव न भवति, अपि तु आचरणे अपि दृश्यते. And then Dayananda Saraswati has been in my heart since long, because I used to go to Rishikesh quite often and go into the ashram. I found a little book about the Bhagavad Gita, which is so helpful for daily life. So this is what I know about Dayananda Saraswati, and I'm so happy to be here and very curious about what's coming next. I booked for a Guru Purnima retreat. It's my first time here. Beautiful atmosphere. Lot of people are studying here, and Pujya Swami Dayananda Ji's ashram is very famous worldwide. And Anaikatti we are blessed to be here in Coimbatore, so we visit Anaikatti ashram very often. And here we are all disciples of Swami Sadatmananda Saraswati. He is our guru, and we've been studying with him for the last few years, and he's been teaching quite a lot. And this retreat we have come here for to study Brahma Vida Ashirvada Paddhati. He is going to give us a Sankshepa. So we are going to enjoy with a lot of our friends. All of us have come. अहं कः इति प्रश्नस्य शास्त्रप्रमाणेन उत्तरं ज्ञातुम् अत्रैव शक्यते. साधारणजनाः वेदान्तविषये जीवनविषये यां व्यवहारिकदृष्टिं स्थापयन्ति तस्याः दृष्टेः परिवर्तनस्य प्रयासः क्रियते अत्र. इमां ज्ञानपरम्परां विश्वेस्मिन् अधिकाधिकजनानां समीपं नेतुं दृढसङ्कल्पः. शास्त्रं सर्वेषां कृते अस्ति, अतः एतत् गुरुकुलं विश्वस्य चतुस्रुभ्यः दिग्भ्यः आगच्छतः प्रत्येकस्य जिज्ञासोः कृते स्वद्वाराणि उद्घाट्य स्थापयति. वयः, देशः, भाषा किमपि वा भवतु, जिज्ञासा अस्ति चेत् पर्याप्तम्. प्रतिदिनं रुद्राभिषेकम् अर्चनादि विशेषपूजानि प्रचलन्ति. श्रीरुद्रत्रिशति अर्चना प्रति गुरुवासरः अस्ति, तथा विशेष प्रसादनैवेद्यानि सन्ति. एकदन्त द स्कूल ऑफ एन्शियंट इंडियन स्टडीज संस्था स्वस्य यात्रायां महत्वपूर्णं पदम् अग्रे नीतवती. अनेकट्टी आर्षविद्यागुरुकुले पूज्य श्री स्वामी सदात्मानंद सरस्वती महाभागानां सन्निधौ एकदन्त संस्कृत फंडामेंटल कोर्स लेवल 4 शास्त्रीय व्याकरणम् आरब्धम्. हमारा वेद पाठशाला में अथर्ववेद शौनक शाखा अध्ययन होता है. इस पाठशाला में पूरे भारतवर्ष से, सभी जगहों से, सभी स्थानों से, अलग अलग जगह से बहुत सारे विद्यार्थी हमारे पाठशाला में आए हुए हैं. आहार निद्रा भयसंततित्वं सामान्यमेतत् पशुभिर्नराणाम्. ज्ञानम हि तेषां. ज्ञान एक ऐसा विशेष चीज है. ज्ञानम हि तेषां अधिकम विशिष्टम ज्ञानेन हीनाः पशुभिः समानाः. और जो भगवान के आशीर्वाद से मनुष्यों को विशेष करके प्राप्त हुआ.
अनेकट्टि अस्माकं कृते केवलं स्थानं नास्ति, एक गुरुसन्निधिः, एक ज्ञानपरम्परा, एकं दायित्वम्। And we are devotees of Swamiji. After finishing my graduation, then till 2015, till Swamiji was there, I was looking after Pujya Swamiji. I was his personal physician. After 2015, till as of date, I am still in Anaikatti Ashramam. And this is our ashramam small clinical setup. It is just like a first aid treatment. And this clinic also, we provide free medical consultation and free medicines to the poor people in and around our ashramam belt. And Dr. Sharada is an obstetric and gynecologist. She has been a Swamiji devotee for a very long time. And Dr. Anand is pediatrician. Sudhamani, who is a clinical psychologist who comes here for alcohol de-addiction and other drug abuse for our tribal children who are around here. And Dr. Satish, cardiologist, he also looks after our tribal patients and poor patients. एकदन्त संस्था संस्कृतस्य प्रचारार्थं सम्यक् कार्यं करोति। तेषां मम आशीर्वादाः पूज्यस्वामिनः अपि अनुग्रहः तेषाम् उपरि भवेत् इति मम प्रार्थना। सर्वदा संस्कृतभाषा प्रचारक्षेत्रे तेषाम् अभिवृद्धिः स्यात् इति भगवन्तं दक्षिणामूर्तिमपि प्रार्थयामः। ओम तत्सत्। सहस्रवर्षाणां भारतीयां ज्ञानपरम्पराम् अद्यापि तेनैव पवित्रत्वेन अग्रे नयत् किञ्चन अपूर्वगुरुकुलम् आर्षविद्यागुरुकुलम् अनैकट्टि। सर्वे एकवारं सन्दर्शयन्तु, जीवनकालस्यापूर्वाम् अनुभूतिं प्राप्नुवन्तु। पुनर्मिलामः। धन्यवादाः।